ततः पक्षिनिनादेन वृक्षभङ्गस्वनेन च बभूवुस्त्राससम्भ्रान्ताः सर्वे लङ्कानिवासिनः विद्रुताश्च भयत्रस्ता विनेदुर्मृगपक्षिणः रक्षसाञ्च निमित्तानि क्रूराणि प्रतिपेदिरे ततो गतायान्निद्रायां राक्षस्यो विकृताननाः तद्वनन्ददृशुर्भग्नं तञ्च वीरं महाकपिम् सता दृष्ट्वा महाबाहुर्महासत्त्वो महाबलः चकारसु महद्रूपं राक्षसीनां भयावहम् ततस्तङ्गिरिसङ्काशमतिकायं महाबलम् राक्षस्यो वानरं दृष्ट्वा पप्रच्छुर्जनकात्मजाम् कोऽयं कस्य कुतो वायं किन्निमित्तमिहागतः कथं त्वया सहानेन संवादः कृत इत्युत आचक्ष्वनो विशालाक्षी मा भूत्ते सुभगे भयम् संवादमसितापाङ्गे त्वया किं कृतवानयम् अथाब्रवीत्तदा साध्वी सीता सर्वाङ्गसुन्दरी रक्षसां भीमरूपाणां विज्ञाने मम का गतिः यूयमेवाभिजानीत योऽयं यद्वा करिष्यति अहिरेव ह्यहेः पादान् विजानाति न संशयः अहमप्यस्य भीतास्मि नैनं जानामि कोऽन्वयम् वेद्मि राक्षसमेवैनं कामरूपिणमागतम् वैदेह्यावचनं श्रुत्वा राक्षस्यो विद्रुता दिशः स्थिताः काश्चित् गताः काश्चिद् रावणाय निवेदितुम् रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपं वानरं भीममाख्यातुमुपचक्रमुः अशोकवनिकामध्ये राजन् भीमवपुः कपिः सीतया कृतसंवादस्तिष्ठत्यमितविक्रमः न च तञ्जानकी सीता हरिं हरिणलोचना अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति वासवस्य भवेद्दूतो दूतो वैश्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया तेन त्वद्भुतरूपेण यत्तत्तव मनोहरं नानामृगगणाकीर्णं प्रमृष्टं प्रमदावनं न तत्र कश्चिदुद्देशो यस्तेन न विनाशितः यत्र सा जानकी सीता स तेन न विनाशितः जानकी रक्षणार्थं वा श्रमाद्वा नोपलक्ष्यते अथवा कश्रमस्तस्य सैव तेनाभिरक्षिता चारुपल्लवपुष्पाढ्यं यन्सीता स्वयमास्थिता प्रवृद्धः शिंशुपावृक्षः स च तेनाभिरक्षितः तस्योग्ररूपस्योग्रत्वं दण्डमाज्ञातुमर्हसि सीता सम्भाषिता येन तद्वनं च विनाशितम् मनः परिगृहीतान्तां तव रक्षो गणेश्वर कस्सीतामभिभाषेत यो न स्यात्यक्तजीवितः राक्षसीनां वचः श्रुत्वा रावणो राक्षसेश्वरः हुताग्निरिव जज्ज्वाल कोपसंवर्तिते क्षणः तस्य क्रुद्धस्य नेत्राभ्यां प्रापतन्नास्रबिन्दवः
दीप्ताभ्यामिव दीपाभ्यां सार्चिषस्नेहबिन्दवः आत्मनः सदृशान् शूरान् किङ्करान् राक्षसान् व्याधिदेशमहातेजा निग्रहार्थं हनूमतः तेषामशीतिसाहस्रं किङ्कराणान्तरस्विनां निर्ययुर्भवनात् तस्मात् कूटमुद्गरपाणयः महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनुमद्ग्रहणोन्मुखाः ते कपिन्तं समासाद्य तोरणस्थमवस्थितम् अभिपेतुर्महावेगाः पतङ्गा इव पावकम् ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः आजघ्नुर्वानरश्रेष्ठं शरैश्चादित्यसन्निभैः मुद्गरैः पट्टिशैः शूलैः प्रासतोमरशक्तिभिः परिवार्य हनूमन्तं सहसातस्थुरग्रतः हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभः क्षितावाविध्यलाङ्गूलं ननाद च महास्वनम् स भूत्वा सुमहाकायो हनुमान् मारुतात्मजः धृष्टमास्फोटयामास लङ्कां शब्देन पूरयन् तस्या स्फोटितशब्देन महता सानुनादिना पेतुर्विहङ्गा गगनादुच्चैश्चेदमघोषयत् जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतान् सर्वरक्षसां तस्य सन्नादशब्देन ते भवन् भयशङ्किताः ददृशुश्च हनूमन्तं सन्ध्यामेघमिवोन्नतम् स्वामि सन्देशनिःशङ्कास्ततस्ते राक्षसाः कपिम् चित्रैः प्रहरणैर्भीमैरभिपेतुस्ततस्ततः सतैः परिवृतः शूरैः सर्वतः स महाबलः आससादाय सम्भीमं परिघन्तोरणाश्रितं सतं परिघमादाय जघानरजनीचरान् सपन्नगमिवादाय स्फुरन्तं विनतासुतः विचचाराम्बरे वीरः परिगृह्य च मारुतिः सहत्वा राक्षसान् वीरान् किङ्करान् मारुतात्मजः युद्धाकाङ्क्षी पुनर्वीरस्तोरणं समुपाश्रितः ततस्तस्माद्भयान्मुक्ताः कतिचित्तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणाय न्यवेदयन् स राक्षसानां निहतं महद्बलं निशम्य राजा परिवृत्तलोचनः समादिदेशाप्रतिमं पराक्रमे प्रहस्तपुत्रं समरे सुदुर्जयम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 34
त्रिचत्वारिंशः सर्गः। ततः स किङ्करान् हत्वा हनुमान् ध्यानमास्थितः। वनं भग्नं मया चैत्यप्रासादो न विनाशितः। तस्मात् प्रासादमप्येवम् इमं विध्वंसयाम्यहम् इति सञ्चिन्त्य मनसा हनुमान् दर्शयन् बलम्। चैत्यप्रासादमाप्लुत्य मेरुशृङ्गमिवोन्नतम् आरुरोह कपिश्रेष्ठो हनुमान् मारुतात्मजः। आरुह्य गिरिसङ्काशम् प्रासादं हरियूथपः। बभौ स सुमहातेजाः प्रतिसूर्य इवोदितः। सम्प्रधृष्य च दुर्धर्षं चैत्यप्रासादमुत्तमम् हनुमान् प्रज्वलन् लक्ष्म्या पारियात्रोपमोऽभवत्। स भूत्वा सुमहाकायः प्रभावान् मारुतात्मजः। धृष्टमास्फोटयामास लङ्कान् शब्देन पूरयन्। तस्या स्फोटितशब्देन महता श्रोत्रघातिना पेतुर्विहङ्गमास्तत्र चैत्यपालाश्च मोहिताः। अस्त्रविज्जयतान् रामो लक्ष्मणश्च महाबलः। राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः। हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतान् सर्वरक्षसाम्। एवमुक्त्वा विमानस्थश्चैत्यस्थान् हरियूथपः। ननाद भीमनिर्ह्रादो रक्षसान् जनयन् भयम्। तेन शब्देन महता चैत्यपालाश्शतं ययुः। गृहीत्वा विविधानस्त्रान् प्रासान् खड्गान् परश्वधान्। विसृजन्तो महाकाया मारुतिं पर्यवारयन्। ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः। आजघ्नुर्वानरश्रेष्ठं बाणैश्चादित्यसन्निभैः। आवर्त इव गङ्गायास्तो यस्य विपुलो महान्। परिक्षिप्य हरिश्रेष्ठं स बभौ रक्षसाङ्गणः। ततो वातात्मजः क्रुद्धो भीमरूपं समास्थितः। प्रासादस्य महन्तस्य स्तम्भं हेमपरिष्कृतम् उत्पाटयित्वा वेगेन हनुमान् पवनात्मजः। ततस्तं भ्रामयामास शतधारं महाबलः। तत्र चाग्निः समभवत् प्रासादश्चाप्यदह्यत। दह्यमानं ततो दृष्ट्वा प्रासादं हरियूथपः। स राक्षसशतं हत्वा वज्रेणीन्द्र इवासुरान्। अन्तरिक्षे स्थितः श्रीवचनमब्रवीत्। मादृशानां सहस्राणि विसृष्टानि महात्मनां। बलिनां वानरेन्द्राणां सुग्रीववशवर्तिनाम्। अटन्ति वसुधां कृत्स्नां वयमन्ये च वानराः। दशनागबलाः केचित् दशगुणोत्तराः। केचिन्नागसहस्रस्य बभूवुस्तुल्यविक्रमाः।
सन्ति चौघबलाः केचित् वायुबलोपमाः अप्रमेयबलाश्चान्ये तत्रासन्हर्योधपाः ईदृग्विधैस्तु हरिभिर्वृतो दन्तनखायुधैः शतैः शतसहस्रैश्च कोटिभिरयुतैरपि आगमिष्यति सुग्रीवः सर्वेषां वो निषूदनः नेयमस्ति पुरीलङ्का न यूयन्न च रावणः यस्मादिक्ष्वाकुनाथेन बद्धं वैरं महात्मना। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 43 सर्गः। 44 सर्गः। सन्दिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतो बली जम्बुमाली महादंष्ट्रो निर्जगामधनुर्धरः रक्तमाल्याम्बरधरस्रग्विरुचिरकुण्डलः महान् विवृत्तनयनश्चण्डः समरदुर्जयः धनुःशक्रधनुः प्रख्यं महद्रुचिरसायकं विस्फारयाणो वेगेन वज्राशनिसमस्वनं तस्य विस्फारघोषेण धनुषो महता दिशः प्रदिशश्च नभश्चैव सहसा समपूर्यत रथेन खरयुक्तेन तमागतमुदीक्ष्य सः हनुमान् वेगसम्पन्नो जहर्ष च ननाद च तन्तोरणविटङ्कस्थं हनुमन्तं महाकपिं जम्बुमाली महाबाहुर्विव्याधनिशितैः शरैः अर्धचन्द्रेण वदने शिरस्येकेन कर्णिना बाह्वोर्विव्याधनाराचैर्दशभिस्तं कपीश्वरम् तस्य चक्षुषुभे ताम्रं शरेणाभिहतं मुखं शरदीवाम्बुजं फुल्लं विद्धं भास्कररश्मिना तत्तस्य रक्तं रक्तेन रञ्जितं शुशुभे मुखं यथाकाशे महापद्मं सिक्तं चन्दनबिन्दुभिः चुकोपबाणाभिहतो राक्षसस्य महाकपिः ततः पार्श्वेति विपुलां ददर्श महतीं शिलां तरसा तां समुत्पाट्य चिक्षेपबलवद्बली तां शरैर्दशभिः क्रुद्धस्ताडयामास राक्षसः विपन्नं कर्म तद्दृष्ट्वा हनुमांश्चण्डविक्रमः सालं विपुलमुत्पाट्य भ्रामयामास वीर्यवान् भ्रामयन्तं कपिं दृष्ट्वा सालवृक्षं महाबलं चिक्षेपसुबहून् बाणान् जम्बुमाली महाबलः सालं चतुर्भिश्चिच्छेद वानरं पञ्चभिर्भुजे उरस्येकेन बाणेन दशभिस्तु स्तनान्तरे सशरैः पूरिततनुः क्रोधेन महतावृतः तमेव परिघङ्गृह्य
भ्रामयामास वेगितः अतिवेगोऽतिवेगेन भ्रामयित्वा बलोत्कटः परिघम्पातयामास जम्बुमालेर्महोरसि तस्य चैव शिरो नास्ति न बाहू न च जानुनी न धनुर्न रथो नाश्वास्तत्रादृश्यन्तनीषवः सह तस्तरसा तेन जम्बुमाली महाबलः पपातनिहतो भूमौ चूर्णिताङ्गविभूषणः जम्बुमालिञ्च निहतं किङ्करांश्च महाबलान् चुक्रोधरावणः श्रुत्वा कोपसंरक्तलोचनः सरोषसंवर्तितताम्रलोचनः प्रहस्तपुत्रो निहते महाबले अमात्यपुत्रानतिवीर्यविक्रमान् समादिदेशाशु निशाचरेश्वरः इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे चतुश्चत्वारिंशः सर्गः पञ्चचत्वारिंशः सर्गः ततस्ते राक्षसेन्द्रेण चोदिता मन्त्रिणां सुताः निर्ययुर्भवनात् तस्मात् सप्तसप्तार्चिवर्चसः महाबलपरीवारा धनुष्मन्तो महाबलाः कृतास्त्रास्त्रविदान् श्रेष्ठाः परस्परजयैषिणः हेमजालपरिक्षिप्तैर्ध्वजवद्भिः पताकिभिः तोयदस्वननिर्घोषैर्वाजियुक्तैर्महारथैः तप्तकाञ्चनचित्राणि चापान्यमितविक्रमाः विस्फारयन्तः संहृष्टास्तटित्वन्त इवाम्बुदाः जनन्यस्तु ततस्तेषां विदित्वा किङ्करान् हतान् बभूवुः शोकसम्भ्रान्ताः सबान्धवसुहृज्जनाः ते परस्परसङ्घर्षात् तप्तकाञ्चनभूषणाः अभिपेतुर्हनूमन्तं तोरणस्थमवस्थितं सृजन्तो बाणवृष्टिं ते रथगर्जितनिस्वनाः वृष्टिमन्त इवाम्भोदा विचेरुर्नैरृताम्बुदाः अवकीर्णस्ततस्ताभिर्हनुमान् शरवृष्टिभिः अभवत्संवृताकारः शैलराडिव वृष्टिभिः सशरान् मोघयामास तेषामाशुचरः कपिः रथवेगञ्च वीराणां विचरन् विमलेऽम्बरे सतैः क्रीडन् धनुष्मद्भिर्व्योम्नि वीरः प्रकाशते धनुष्मद्भिर्यथा मेघैर्मारुतः प्रभुरम्बरे सकृत्वानिनदङ्घोरं त्रासयंस्तां महाचमूं चकार हनुमान् वेगं तेषु रक्षस्सु वीर्यवान् तलेनाभ्यहनत् कांश्चित् पादैः कांश्चित् परन्तपः मुष्टिनाभ्यहनन् कांश्चिन्नखैः कांश्चित् व्यदारयत् प्रममाथोरसा कांश्चिदूरुभ्यामपरान् कपिः केचित्तस्य निनादेन तत्रैव पतिता भुवि ततस्तेष्ववसन्नेषु भूमौ निपतितेषु च तत्सैन्यमगमत्सर्वं दिशो दशभयार्दितं विनेदुर्विस्वरन्नागा निपेतुर्भुवि वाजिनः भग्ननीडध्वजच्छत्रैर्भूश्च कीर्णाभवद्रथैः स्रवता रुधिरेणाथ
स्रवन्त्यो दर्शिताः पथि विविधैश्च स्वरैर्लङ्का ननादविकृतं तदा सतान् प्रवृद्धान् विनिहत्य राक्षसान् महाबलश्चण्डपराक्रमः कपिः युयुत्सुरन्यैः पुनरेव राक्षसैस्तमेव वीरोऽभिजगामतोरणम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे पञ्चचत्वारिंशः सर्गः षट्चत्वारिंशः सर्गः हतान् मन्त्रिसुतान् बुद्ध्वा वानरेण महात्मना रावणः संवृताकारश्चकारमतिमुत्तमम् सविरूपाक्षयूपाक्षौ दुर्धरं चैव राक्षसम् प्रघसंभासकर्णं च पञ्चसेनाग्रनायकान् सन्दिदेशदशग्रीवो वीरान्नयविशारदान् हनुमद्ग्रहणे व्यग्रान् वायुवेगसमान् युधि यातसेनाग्रगाः सर्वे महाबलपरिग्रहाः सवाजिरथमातङ्गाः सकपिश्शास्यतामिति यत्नैश्च खलु भाव्यं स्यात् तमसाद्यवनालयम् कर्म चापि समाधेयं देशकालाविरोधिनं न ह्यहन्तं कपिं मन्ये कर्मणा प्रतितर्कयन् सर्वथा तन्महद्भूतं महाबलपरिग्रहम् भवेदिन्द्रेण वा सृष्टमस्मदर्थं तपोबलात् स नागयक्षगन्धर्वा देवासुरमहर्षयः युष्माभिः सहितैः सर्वैर्मया सह विनिर्जिताः तैरवश्यं विधातव्यं व्यलीकं किञ्चिदेव नः तदेव नात्र सन्देहः प्रसह्य परिगृह्यताम् नावमान्यो भवद्भिश्च हरिर्धीरपराक्रमः दृष्टा हि हरयः पूर्वं मया विपुलविक्रमाः वाली च सह सुग्रीवो जाम्बवांश्च महाबलः नीलसेनापतिश्चैव ये चान्ये द्विविदादयः नैव तेषां गतिर्भीमा न तेजो न पराक्रमः न मतिर्न बलोत्साहो न रूपपरिकल्पनम् महत्सत्त्वमिदं ज्ञेयं कपिरूपं व्यवस्थितं प्रयत्नं महदास्थाय क्रियतामस्य निग्रहः कामन् लोकास्त्रयस्येन्द्राः ससुरासुरमानवाः भवतामग्रतस्थातुं न पर्याप्ता रणाजिरे तथापि तु न यज्ञेन जयमाकाङ्क्षता रणे आत्मा रक्ष्यः प्रयत्नेन युद्धसिद्धिर्हि चञ्चला ते स्वामि वचनं सर्वे प्रतिगृह्य महौजसः समुत्पेतुर्महावेगा हुताशसमतेजसः रथैर्मत्तैश्च मातङ्गैर्वाजिभिश्च महाजवैः शस्त्रैश्च विविधैस्तीक्ष्णैर्सर्वैश्चोपचिताबलैः ततस्तन्ददृशुर्वीरा दीप्यमानं महाकपिं रश्मिमन्तमिवोद्यन्तं स्वतेजोरश्मिमालिनं तोरणस्थं महासत्त्वं महावेगं महाबलं महामतिं महोत्साहं महाकायं महाभुजम्
तं समीक्ष्यैव ते सर्वे दिक्षु सर्वास्वस्थिताः तैस्तैः प्रहरणैर्भीमैरभिपेतुस्ततस्ततः तस्य पञ्चायसास्तीक्ष्णाश्चिताः पीतमुखाः शराः शिरस्युत्पलपत्राभा दुर्धरेण निपातिताः स तैः पञ्चभिराविद्धशरैः शिरसि वानरः उत्पपात नदन्व्योम्नि दिशो दश विनादयन् ततस्तु दुर्धरो वीरः सरथः सज्यकार्मुकः किरन्शरशतैस्तीक्ष्णैरभिपेदे महाबलः स कपिर्वारयामास तं व्योम्निशरवर्षिणं वृष्टिमन्तं पयोदान्ते पयोदमिव मारुतः अर्ध्यमानस्ततस्तेन दुर्धरेणानिलात्मजः चकारकदनं भूयो व्यवर्धत च वेगवान् स दूरं सहसोत्पत्य धुर्धरस्य रथे हरिः निपपात महावेगो विद्युद्राशिर्गिरारिव ततः समथिताष्टाश्वं रथं भग्नाक्षकूबरं विहायन्यपतद्भूमौ दुर्धरस्त्यक्तजीवितः तं विरूपाक्षयूपाक्षौ दृष्ट्वा निपतितं भुवि सञ्जातरोषौ दुर्धर्षा उत्पेतुः अरिन्दमौ सताभ्यां सहसोत्पत्य विष्ठितो विमलेम्बरे मुद्गराभ्यां महाबाहुर्वक्षस्यभिहतः कपिः तयोर्वेगवतोर्वेगं विनिहत्य महाबलः निपपात पुनर्भूमौ सुपर्णसमविक्रमः ससालवृक्षमासाद्य तमुत्पाट्य च वानरः तावुभौ राक्षसौ वीरौ जघानपवनात्मजः ततस्तान् स्त्रीन् हतान् ज्ञात्वा वानरेण तरस्विना अभिपेदे महावेगः प्रसह्य प्रघसो हरिम् भासकर्णश्च संक्रुद्धः शूलमादाय वीर्यवान् एकतः कपिशार्दूलं यशस्विनमवस्थितं पट्टिशेन शिताग्रेण प्रघसः प्रत्ययोधयत् भासकर्णश्च शूलेन राक्षसः कपिसत्तमम् सताभ्यां विक्षतैर्गात्रैरसृग्दिग्धतनूरुहः अभवद्वानरः क्रुद्धो बालसूर्यसमप्रभः समुत्पाट्य गिरेशृङ्गं समृगव्यालपादपं जघान हनुमान् वीरो राक्षसौ कपिकुञ्जरः ततस्तेष्ववसन्नेषु सेनापतिषु पञ्चसु बलं तदवशेषं च नाशयामास वानरः अश्वैरश्वान् गजैर्नागान् योधैर्योधान् रथैर्रथान् स कपिर्नाशयामास सहस्राक्ष इवासुरान् हतैर्नागैश्च तुरगैर्भग्नाक्षैश्च महारथैः हतैश्च राक्षसैर्भूमि रुद्धमार्गासमन्ततः ततः कपिस्तान् ध्वजिनीपतीन् रणे निहत्य वीरान् सबलान् सवाहनान् तदेव वीरः परिगृह्य तोरणं कृतक्षणः काल इव प्रजाक्षये इत्यार्षे श्रीमद् रामायणे
सुन्दरकाण्डे षट्चत्वारिंशः सर्गः। सप्तचत्वारिंशः सर्गः। सेनापतीन् पञ्चशतु प्रमापितान् हनुमतासानुचरान् सवाहनान् समीक्ष्य राजा समरोद्धतोन्मुखं कुमारमक्षं प्रसमैक्षताग्रतः स तस्य दृष्ट्यर्पणसम्प्रचोदितः प्रतापवान् काञ्चनचित्रकार्मुकः समुत्पपाताथ सदस्युदीरितो द्विजातिमुख्यैर्हविषेव पावकः ततो महद्बालदिवाकरप्रभं प्रतप्तजाम्बूनदजालसन्ततं रथं समास्थाय ययौ सवीर्यवान् महाहरिन्तं प्रति नैरृतर्षभः ततस्तपः सङ्ग्रहसञ्चयार्जितं प्रतप्तजाम्बूनदजालशोभितं पताकिनं रत्नविभूषितध्वजं मनोजवाष्टाश्ववरैः सुयोजितं सुरासुराधृष्यमसङ्गचारिणं रविप्रभं व्योमचरन् समाहितं सतूर्णमष्टासि निबद्धबन्धुरं यथाक्रमावेशितशक्तितोमरं विराजमानं प्रतिपूर्णवस्तुना सहेमदाम्ना शशिसूर्यवर्चसा दिवाकराभं रथमास्थितस्ततः स निर्जगामामरतुल्यविक्रमः सपूरयन् खञ्चमहीं च साचलान् तुरङ्गमातङ्गमहारथस्वनैः बलैः समेतैः सहितो रणस्थितं समर्थमासीनमुपागमत्कपिम् सतं समासाद्य हरिं हरीक्षणो युगान्तकालाग्निमिव प्रजाक्षये अवस्थितं विस्मितजातसम्भ्रमः समैक्षताक्षो बहुमानचक्षुषा स तस्य वेगं च कपेर्महात्मनः पराक्रमं चारिषु पार्थिवात्मजः विचारयन् स्वं च बलं महाबलो हिमक्षये सूर्य इवाभिवर्धते सजातमन्युः प्रसमीक्ष्य विक्रमं स्थिरं स्थिरः संयति दुर्निवारणं समाहितात्मा हनुमन्तमाहवे प्रचोदयामास शरैस्त्रिभिश्रितैः ततः कपिं प्रसमीक्ष्य गर्वितं जितश्रमं शत्रुपराजयोर्जितम् अवैक्षताक्षः समुदीर्णमानसः सबाणपाणिः प्रगृहीतकार्मुकः सहेमनिष्काङ्गदचारुकुण्डलः समाससादाशु पराक्रमः कपिं तयोर्बभूवाप्रतिमः समागमः सुरासुराणामपि सम्भ्रमप्रदः ररास भूमिर्न ततापभानुमान् ववौ न वायुः प्रचचाल चाचलः कपेः कुमारस्य च वीक्ष्य संयुगं ननादचद्यौ रुदधिश्च चुक्षुभे ततः स वीरः सुमुखान् पतत्रिणः सुवर्णपुङ्खान् सविषानिवोरगान् समाधिसंयोगविमोक्षतत्त्वविच्छरानधत्रीन् कपिमूर्ध्न्यपातयत् सतैः शरैर्मूर्ध्नि समन्निपातितैः क्षरन्नसृग्दिग्धविवृद्धलोचनः नवोदितादित्यनिभः शरांशुमान् व्यराजतादित्य इवांशुमालिकः ततः स पिङ्गाधिपमन्त्रिसत्तमः समीक्ष्य तं राजवरात्मजं रणे उदग्रचित्रायुधचित्रकार्मुकं जहर्षचापूर्यतचाहवोन्मुखः समन्दराग्रस्थ इवांशुमालिको
विवृद्धकोपो बलवीर्यसंयुतः कुमारमक्षं सबलं सवाहनं ददाह नेत्राग्निमरीचिभिस्तदा ततः स बाणासनचित्रकार्मुकः शरप्रवर्षो युधिराक्षसाम्बुदः शरान्मुमोचाशु हरीश्वराचले वलाहको वृष्टिमिवाचलोत्तमे ततः कपिस्तं रणचण्डविक्रमं विवृद्धतेजो बलवीर्यसंयुतं कुमारमक्षं प्रसमीक्ष्य संयुगे ननादहर्षाद्घनतुल्यविक्रमं सबालभावाद्युधिवीर्यदर्पितः प्रवृद्धमन्युः क्षतजोपमेक्षणः समाससादाप्रतिमं कपिं रणे गजो महाकूपमिवावृतं तृणैः स तेन बाणैः प्रसभन्निपातितैश्चकारनादं घननादनिस्वनः समुत्पपाताशु नभः समारुतिर्भुजोरुविक्षेपणघोरदर्शनः समुत्पतन्तं समभिद्रवद्बली स राक्षसानां प्रवरः प्रतापवान् रथिश्रेष्ठतमः किरणशरैः पयोधरः शैलमिवाश्मवृष्टिभिः सतान् शरांस्तस्य विमोक्षयन् कपिश्चचार वीरः पथि वायुसेविते शरान्तरे मारुतवद्विनिष्पतन् मनोजवः संयतिचण्डविक्रमः तमात्तबाणासनमाहवोन्मुखं खमास्तृणन्तं विशिखैः शरोत्तमैः अवैक्षताक्षं बहुमानचक्षुषा जगामचिन्ताञ्च समारुतात्मजः ततः शरैर्भिन्नभुजान्तरः कपिः कुमारवीरेण महात्मना नदन् महाभुजः कर्मविशेषतत्त्वविद्विचिन्तयामास रणे पराक्रमम् अबालवद्बालदिवाकरप्रभः करोत्ययं कर्म महन्महाबलः न चास्य सर्वाहवकर्मशोभिनः प्रमापणी मे मतिरत्र जायते अयं महात्मा च महाश्च वीर्यतः समाहितश्चातिसहश्च संयुगे असंशयं कर्म गुणोदयादयं सनागयक्षैर्मुनिभिश्च पूजितः पराक्रमोत्साहविवृद्धमानसः समीक्षते मां प्रमुखाग्रतस्थितः पराक्रमो ह्यस्य मनांसि कम्पयेत् सुरासुराणामपि शीघ्रगामिनः न खल्वयन्नाभिभवेदुपेक्षितः पराक्रमो ह्यस्य रणे विवर्धते प्रमापणन्त्वेव ममाद्य रोचते न वर्धमानोऽग्निरुपेक्षितुं क्षमः इति प्रवेगन्तु परस्य तर्कयन् स्वकर्मयोगं च विधाय वीर्यवान् चकार वेगन्तु महाबलस्तदा मतिं च चक्रेस्य वधे महाकपिः स तस्य तानष्टहयान् महाजवान् समाहितान् भारसहान् विवर्तने जघानवीरः पथि वायुसेविते तलप्रहारैः पवनात्मजः कपिः ततस्तलेनाभिहतो महारथः स तस्य पिङ्गाधिपमन्त्रिनिर्जितः प्रभग्ननीडः परिमुक्तकूबरः पपात भूमौ हतवाजिरम्बरात् सतं परित्यज्य महारथो रथं सकार्मुकः खड्गधरः खमुत्पतन् तपोभियोगादृशिरुग्रवीर्यवान् विहाय देहं मरुतामिवालयम् ततः कपिस्तं विचरन्तमम्बरे
पतत्रिराजानिलसिद्धसेविते समेत्य तं मारुततुल्यविक्रमः क्रमेण जग्राह सपादयोर्दृढम् सतं समाविध्य सहस्रशः कपिर्महोरगङ्गृह्य इवाण्डजेश्वरः मुमोच वेगात् पितृतुल्यविक्रमो महीतले संयति वानरोत्तमः सभग्नबाहुरुकटिशिरोधरः क्षरन्नसृङ्निर्मथितास्थिलोचनः प्रभिन्नसन्धिः प्रविकीर्णबन्धनो हतः क्षितौ वायुसुतेन राक्षसः महाकपिर्भूमितले निपीड्यतं चकार रक्षोऽधिपतेर्महद्भयम् महर्षिभिश्चक्रचरैर्महाव्रतैः समेत्य भूतैश्च स यक्षपन्नगैः सुरैश्च सेन्द्रैर्भृशजातविस्मयैर्हते कुमारे स कपिर्निरीक्षितः निहत्य तं वज्रिसुतोपमं रणे कुमारमक्षं क्षतजोपमेक्षणं तमेव वीरोऽभिजगामतोरणं कृतक्षणः काल इव प्रजाक्षये। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे सप्तचत्वारिंशः सर्गः। अष्टचत्वारिंशः सर्गः। ततस्तु रक्षोऽधिपतिर्महात्मा हनूमताक्षे निहते कुमारे मनः समाधाय सदेवकल्पं समादिदेशेन्द्रजितं सरोषः त्वमस्त्रविच्छस्त्रविदां वरिष्ठः सुरासुराणामपि शोकदाता सुरेषु सेन्द्रेषु च दृष्टकर्मा पितामहाराधनसञ्चितास्त्रः तवास्त्रबलमासाद्य नासुरानमरुद्गणाः न शेकुः समरे स्थातुं सुरेश्वरसमाश्रिताः न कश्चित् त्रिषु